इपिजी पाठशालायां अत्र भवतां समेषां स्वागतं अभिनंदनं च। मम नाम डॉक्टर विष्णुपद महापात्र अस्ति। अत्र श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य न्याय वैशेषिक विभागे सहाचार्य रूपेण कार्यरतो अस्मि। मत्कृते निर्धारित विषय वर्तते अक्षपादीय न्याय दर्शनम्। तत्र पूर्वस्मिन् पाठ्यक्रमे अस्माभिः पाठितः न्यायदर्शनस्य वैशिष्ट्यं तत्र च आचार्याणां सूत्रकाराणां परिचयः एतद् विषयम् अधिकृत्य अस्माभिः पूर्वपाठ्यक्रमे अत्र चर्चा उपस्थापिता। सम्प्रति तु न्यायदर्शनस्य विद्यते य खलु सूत्रग्रन्थः न्यायसूत्रं। तत्र न्यायसूत्रे आन्निकानां प्रकरणानां च यद् महत्त्वं विद्यते तद् अद्य अस्माभिः पाठ्यते अध्याप्यते अधीयते च। तत्र इदम् अवधातव्यं न्यायदर्शनस्य सूत्रकारः वर्तते महर्षि अक्षपादगौतमः। तेषां सूत्रकाराणां जो हि सूत्रग्रन्थः विद्यते तत्र सूत्रग्रन्थे पञ्च अध्यायाः सन्ति। प्रत्येक अध्यायेषु आह्निकद्वयं विद्यते। तम् आहत्य अत्र सूत्रग्रन्थे नाम पञ्चाध्यायात्मक न्यायसूत्रग्रन्थे दश आह्निकानि विद्यन्ते। तत्रापि एवमपि अवधातव्यं न्यायसूत्रग्रन्थे अष्टाविंशति उत्तर पञ्चशतानि सूत्राणि विद्यन्ते। सर्वम् आहत्य चतुरशीति प्रकरणानि अपि तत्र विद्यन्ते। षट्षष्ट्युत्तर ऊनविंशतिशतानि पदानि विद्यन्ते। अक्षराणि च पञ्चाशत्युत्तर त्र्यशीतिशतानि अक्षराणि तत्र विद्यन्ते। अर्थात् एतेन ज्ञायते अत्र न्यायसूत्रग्रन्थे मुख्यतः पञ्च अध्यायाः सन्ति। तत्र प्रत्येकाध्याये आह्निकद्वयं विद्यते। यानि च प्रकरणानि अपि तत्र विद्यन्ते तत्र के के विषयाः महर्षिभिः प्रतिपादिता तं विषयम् अधिकृत्य अत्र किञ्चित् उपस्थाप्यते। तत्र न्यायदर्शनस्य अभिधेयं यत् तत्त्वं विद्यते तत्र प्रमाणमेव मुख्यं, प्रमेयमपि मुख्यम्। अन्ये जे पदार्था अर्थात् न्यायसूत्रे प्रथमसूत्रस्य निर्वचनावसरे महर्षिभिः अक्षपादैः तत्र प्रथमसूत्रम् इत्थम् उद्घोषितं प्रमाणप्रमेयसंशयप्रयोजनदृष्टान्तसिद्धान्त अवयवतर्कनिर्णयवादजल्पवितण्डाहित्वाभासच्छलजातिनिग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसादिगमः। एतेन ज्ञायते प्रमाणपदार्थतः निग्रहस्थानपदार्थं यावत् नैयायिकैः षोडशपदार्थाः स्वीक्रियन्ते प्रमाणादिभेदात्। तत्र न्यायदर्शनस्य प्रथमम् अभिधेयं तत्त्वं विद्यते प्रमाणं, तदनन्तरं च प्रमेयम्। अन्ये जे संशयादयः पदार्थाः सन्ति ते तु प्रमाण उपयोगित्वेन विद्यन्ते। अर्थात् संशयादारभ्य ये चतुर्दशः पदार्थाः अवशिष्टाः सन्ति ते प्रमाण उपयोगित्वेन अत्र परिगणिताः सन्ति।
तत्र प्रमाणम् अन्तर प्रमेयस्य सिद्धिः न भवति इति कृत्वा आदौ प्रमाणशब्दस्य उल्लेखः सूत्रकारैः गौतमैः अत्र अभिहितः। यद्यपि प्रमाणस्य मङ्गलार्थकत्वेऽपि प्रयोगः विष्णुसहस्रनामादिग्रन्थेषु दृश्यते, तथापि अत्र प्रमाकरणं प्रमाणं वा प्रमीयते अनेन इति प्रमाणम् इति करणव्युत्पत्त्या वा भवतु, प्रमीयते इति प्रमाणम् इति भावव्युत्पत्त्या वा भवतु, अत्र वस्तुसापेक्षतया करणार्थेऽपि ग्रहणं कर्तव्यं, भावार्थेऽपि प्रमाणं प्रमा इत्यर्थोऽपि अत्र ग्रहीतुं शक्यते। तच्च प्रमाणं न्यायमते चतुर्विधं भवति, उक्तं च सूत्रकारेण प्रत्यक्षानुमानोपमानशब्दाः प्रमाणानि। तत्र प्रत्यक्षम् अनुमानम् उपमानं शब्द इति भेदाद्यत् प्रमाणस्य चातुर्विध्यं सूत्रकारैः प्रतिपादितं। तत्र अनुमानं स्वार्थपरार्थभेदेन द्विविधमपि भवितुमर्हति, परन्तु सूत्रकारैः तत्पूर्वकमनुमानं त्रिविधं पूर्ववत् शेषवत् सामान्यतो दृष्टञ्च इति सूत्रमाध्यमेन अनुमानस्य त्रैविध्यम् उपपादितम्। एवञ्च शब्दस्यापि दैविध्यं दृष्टादृष्टभेदात् तैः उपपादितम्। तत्सर्वम् आहत्य तत्र प्रथमप्रकरणे तैः प्रमाणस्य प्रतिपादनं कृतं। न्यायमते प्रमेयं द्वादशविधं विद्यते, आत्मशरीरेन्द्रियार्थबुद्धिमनःप्रवृत्तिदोषप्रत्यभावफलदुःखापवर्गास्तु प्रमेयम् इति सूत्रे प्रमेयस्य द्वादशप्रकारकत्वं तैः उद्घोषितम्। अनुमानस्य यद् दैविध्यम् अस्माभिः उच्यते स्वार्थपरार्थभेदेन, तत्र परार्थानुमानं स्वरूपनिष्पादकङ्गत्वेन फलसंरक्षङ्गत्वेन च ग्रहीतुं शक्यते। तत्र स्वरूपनिष्पादक अङ्गत्वेन न्यायपूर्वाङ्गम् अर्थसंशयप्रयोजनं दृष्टान्त इति पदार्थत्रयाणां, न्यायत्वेन अवयवानां न्यायाश्रयत्वेन सिद्धान्तस्य, न्यायोत्तरङ्गत्वेन तर्कनिर्णयस्य ग्रहणं भवितुम् अर्हति। फलसंरक्षङ्गकत्वेन वादजल्पवितण्डाहित्वाभासछलजातिनिग्रहस्थानानां पदार्थानां ग्रहणं भवितुम् अर्हति। तत्र एतत् सर्वं मनसि निधाय एवं वक्तुं शक्यते, चतुर्विधेषु प्रमाणेषु अनुमानस्य दैविध्यं स्वार्थं परार्थं चेति। तत्र परार्थानुमानं तावत् व्याप्त्यनुभवशून्यानाम् इतरेषाम् अपि अनुमित्युत्पादकतया प्रमाणेषु असाधारणं स्थानं भजते। एतदेव न्यायपदेन अभिधीयते। तस्य स्वरूपनिष्पादनोपयोगिनः सप्तपदार्थः संशयप्रयोजनदृष्टान्तसिद्धान्त अवयवतर्कनिर्णयाः तत्त्वनिर्णयात्मकस्य न्यायफलस्य संरक्षणोपयोगिनः सप्तपदार्थाः भवन्ति, वादजल्पवितण्डाहित्वाभासछलजातिनिग्रहस्थानानि चेति। दशानाम् आण्विकानां परिचयस्य निर्वचनवेलायाम् इत्थं वक्तुं शक्यते, न्यायशास्त्रं पञ्चाध्यायात्मकं, तत्र प्रत्यध्यायम् आण्विकद्वयम् आहत्य दश आण्विकानि भवन्ति। तेषु आण्विकेषु प्रमाणप्रमेयसंशयप्रयोजनप्रवृत्तयः षोडशपदार्थाः निरूप्यन्ते। ते च पदार्थाः प्रथमसूत्रे अख्यपादेन निर्दिष्टा। प्रमाणप्रमेयसंशयप्रयोजनदृष्टान्तसिद्धान्तावयवतर्कनिर्णयवादजल्पवितण्डाहित्वभासच्छलजातिनिग्रहस्थानानां तत्त्वज्ञानान्निःश्रेषादिगमः इति। दशसु आण्विकेषु प्रतिपाद्याः विषयापि सन्ति, तं विषयम् अङ्गीकृत्य अत्र किञ्चित् उपस्थाप्यते। तत्र प्रथमाध्यायस्य प्रथमान्निके प्रमाणादिपदार्थानां लक्षणं प्रतिपादितं विद्यते। द्वितीयान्निके वादादिसप्तपदार्थानां लक्षणं विद्यते। द्वितीयाध्यायस्य प्रथमान्निके संशयस्य परीक्षा, प्रमाणचतुष्टयस्य परीक्षा, तत्र अप्रामाण्यशङ्का तादृशशङ्कायाः निराकरणञ्च विद्यते। द्वितीयाध्यायस्य द्वितीयान्निके अर्थापत्यादेः चतुर्षु प्रमाणेषु
कथम अंतर्भावः तस्य विचारः तत्र विद्यते। तृतीयाध्यायस्य प्रथमान्निके आत्मादि प्रमेय चतुष्टयस्य परीक्षणं विद्यते। तृतीयाध्यायस्य द्वितीयान्निके द्वयोः प्रमेययोः नाम बुद्धिमनसो निरूपणं विद्यते। चतुर्थाध्यायस्य प्रथमान्निके प्रवृत्त्यादि प्रमेय षटक परीक्षणं विद्यते। चतुर्थाध्यायस्य द्वितीयान्निके दोष निमित्तकत्व निरूपणं विद्यते। अवयवादि स्वरूपाणामपि निरूपणं तत्र विद्यते। पंचमाध्यायस्य प्रथमान्निके जाते है भेदं वा जाते है जो ही भेदः दृश्यते तेषां भेद तत्त्वानां एव विवेचनं पंचमाध्यायस्य प्रथमान्निके विद्यते। एवञ्च अर्थात् जाते लक्षणं भवति साधर्म्य वैधर्म्याभ्यां प्रत्यवस्थानं जाति भवति। सा च जाति एकात्मिका बहुविधात्मिका वा इति संशयं मनसि निधाय तत्र जाते बहुविधात्मकत्वं लक्षणपुरस्सरं सूत्रकारैः तत्र उपस्थापितम्। एवञ्च पञ्चमाध्यायस्य द्वितीयान्निके निग्रहस्थानस्य यो हि भेदः विद्यते तस्य भेदस्य प्रतिज्ञापूर्वकं निर्वचनं तेषां भेदानामपि स्वरूपनिर्वचनं सूत्रकारैः अख्यपादैः तत्र कृतं। संशयपरीक्षणं संशयस्य किं कारणं किं तस्य स्वरूपम् इत्येवं विचारः। प्रमाणचतुष्टयं प्रत्यक्षानुमानोपमानशब्दाः। आत्मादिप्रमेयचतुष्टयं आत्मशरीरेन्द्रियार्थः। प्रवृत्त्यादिप्रमेयषटकं प्रवृत्तिदोषप्रत्यभावफलदुःखापवर्गः विद्यन्ते। एतेषां विवेचनं यथाजथं तत्र पञ्चाध्यात्मग्रन्थस्य तत्तद् अन्निकेषु विवेचनं विद्यते। तत्र अन्निकस्थानं प्रकरणानां परिचयः तत्र पञ्चाध्यायात्मकेषु सूत्रग्रन्थेषु आदिमाध्यायः प्रथमाध्यायः तत्रापि प्रथमान्निकं विद्यते। तत्र यानि प्रकरणानि सन्ति तेषां स्वरूपम् ईदृशं विद्यते। अभिधेयप्रयोजनसम्बन्धप्रतिपादनाय तत्र सूत्रद्वयम् उपस्थापितं। प्रमाणलक्षणस्य वा प्रमाणस्वरूपस्य विवेचनाय सूत्रकारैः षट्सूत्राणाम् उल्लेखः कृतः। प्रमेयलक्षणनिर्वचनाय तत्र चतुर्दशसूत्राणाम् उल्लेखः कृतः। न्यायपूर्वाङ्गलक्षणप्रतिपादनाय सूत्रत्रयस्य उल्लेखः कृतः। न्यायाश्रयसिद्धान्तस्वरूपप्रतिपादनाय षट्सूत्राणाम् उल्लेखः कृतः। न्यायस्य स्वरूपप्रतिपादनाय अष्टसूत्राणाम् उल्लेखः कृतः। न्यायोत्तराङ्गलक्षणप्रतिपादनाय सूत्रद्वयस्य प्रतिपादनम् आचार्यैः सूत्रकारैः अख्यपादगौतमैः प्रतिपादितम्। एतत् सर्वं तत्र सङ्केतमाध्यमेन अस्माभिः प्रतिपादितः। तत्स्वरूपतः शास्त्रस्य अस्य अभिधेयः प्रमाणप्रमेयसंशयप्रयोजनदृष्टान्तसिद्धान्त अवयवतर्कनिर्णयवादजल्पवितण्डाहित्ताभाषा षोडशपदार्थाः सन्ति। प्रयोजनम् अर्थात् न्यायशास्त्रस्य यत् प्रयोजनं भवति तदेव मुख्यं प्रयोजनम् अपवर्गः। अर्थात् अपवर्गस्य प्राप्तिः कथं भवितुमर्हति तस्य चर्चा अत्र बृहद्रूपेण विस्तृतरूपेण वर्तते। समेषां दार्शनिकानां एकमेव लक्ष्यं भवति संसारदुःखात् कथं मुक्ति प्राप्तुं शक्यते। तदेव लक्ष्यम् अत्रापि न्यायदर्शनेपि वर्तते। सांसारिकदुःखादीनां निवृत्तिर्भवेत् तदनन्तरं च मोक्षस्य प्राप्तिः भवेत् यत्र च पुनः दुःखस्य आविर्भावः भवितुं नार्हति। तादृशं चरमलक्ष्यं मोक्ष एव अत्र न्यायदर्शनस्य प्रयोजनं विद्यते। तयोः सम्बन्धः पदार्थतत्त्वज्ञानेन आत्मतत्त्वज्ञानं तथा मिथ्याज्ञाननिवृत्तिः तथा दोषनिवृत्तिः तथा प्रवृत्तिविरहः तथा जन्माभावः तथा दुःखानाम् आत्यन्तिकनिवृत्ति अपवर्गः। यत् प्रयोजनं नैयायिकानां विद्यते अपवर्गः तस्य अपवर्गस्य कथं प्राप्तिः भवितुम् अर्हति इति जिज्ञासायां तत्र सूत्रकारे उक्तं
पदार्थ तत्व ज्ञानान मोक्ष साक्षात् भवितुम् नार्हति अपितु पदार्थ तत्व ज्ञानेन मिथ्या ज्ञानस्य निवृत्तिः मिथ्या ज्ञान निवृत्तौ च दोष ज्ञानस्य निवृत्तिः दोष ज्ञान निवृत्तौ सति प्रवृत्तेनाशः प्रवृत्तिनाशे सति जन्मनाशः जन्मनाशे सति एकविंशत्यात्मक दुःखस्य निवृत्ति भवति अतः आत्यंतिक दुःख निवृत्तिरेव मोक्षः तत्रापि सूत्रद्वयं तै प्रतिपादितं दुःख जन्म प्रवृत्ति दोष मिथ्या ज्ञानानाम् उत्तरोत्तरापाय तदनन्तरापाय अपवर्गः तदत्यंत विमोक्ष अपवर्गः अर्थात दुःखानां आत्यंतिक निवृत्ति मोक्ष भवति इति नैयायिकानां सिद्धान्त विद्यते प्रमाणानि तत्र चतुर्विधानि सन्ति प्रत्यक्षानुमान उपमान शब्दभेदात् प्रमेयमपि द्वादशविधं विद्यते तथा च सूत्रम् आत्मशरीरेन्द्रियार्थ बुद्धिमना प्रवृत्तिदोष प्रत्यभाव फल दुःखापवर्गास्तु प्रमेयम् अर्थात आत्मा शरीरम इंद्रियम अर्थ बुद्धि मनः प्रवृत्ति दोषः प्रत्यभाव फलम दुःखम अपवर्ग इति द्वादश प्रकारकं प्रमेयम् न्यायशास्त्रे विद्यते न्यायस्य पूर्वांगत्वेन संशयस्य प्रयोजनस्य दृष्टान्तस्य च पदार्थत्रयस्य ग्रहणमत्र भवितुमर्हति न्यायाश्रयत्वेन सिद्धान्तस्य अर्थात् सिद्धान्त न्यायमते चतुर्विधाः सर्वतंत्र प्रतितंत्र अधिकरण अभ्युपगभेदेन चतुर्विधा भवति तेषां चतुर्विधानां सिद्धान्तानां न्यायाश्रयत्वेन अत्र प्रथमाध्यायस्य प्रथमान्विके विवेचनं विद्यते प्रतिज्ञाहेतु उदाहरण उपनय निगमनानां पञ्चानां अवयवानां समुदायः न्यायो भवति एतेषां पञ्चानां अवयवानां समुदायत्वेन जो हि न्यायस्य अवधारणा विद्यते तस्य न्यायस्य स्वरूपमपि प्रथमाध्यायस्य प्रथमान्विके विवेचितं विद्यते न्यायस्य उत्तरांगत्वेन तर्कनिर्णयरूप पदार्थद्वयस्य विवेचनमपि प्रथमाध्यायस्य प्रथमान्विके विद्यते एतेन अस्माभिः ज्ञातं प्रथमाध्यायस्य प्रथमान्विके विशेषतः सप्ततत्त्वानां विवेचनं विद्यते प्रथमाध्यायस्य द्वितीयान्विके तत्त्वचतुष्टयं विद्यते कथालक्षणं हेत्वाभासलक्षणं छललक्षणं जातिनिग्रहस्थानलक्षणं विद्यते तत्र कथालक्षणप्रसङ्गे सूत्रत्रयस्य उपपादनं महर्षिभिः कृतं हेत्वाभासलक्षणस्वरूपनिर्वचनावसरे षट्सूत्राणाम् उल्लेखः सूत्रकारी कृतः छलस्वरूपनिर्वचनावसरे अष्टसूत्राणाम् उल्लेखः कृतः जातिनिग्रहस्थानस्वरूपनिर्वचनावसरे सूत्रत्रयस्य सूत्रकारी उल्लेखः कृतः तत्र एवं ज्ञातव्यं प्रथमक्रमे अर्थात प्रथमाध्यायस्य द्वितीयान्विके यत् तत्त्वचतुष्टयं तैः उपपादितं तत्र प्रथमतत्त्वं यत् कथालक्षणं विद्यते तत्र कथालक्षणस्य स्वरूपनिर्वचनावसरे तैः कथायाः ये भेदाः सन्ति अर्थात कथा तत्र त्रिविधा भवति बादजल्पवितण्डाभेदात् तत्र बादकथायाः जल्पकथायाः वितण्डाकथायाश्च प्रथमतत्त्वेन तत्र विवेचनं विद्यते न्यायशास्त्रे पञ्च हेत्वाभासाः सन्ति तथा च सूत्रकारे तत्र उक्तं सव्यविचारविरुद्ध प्रकरणसम साध्यसमकालातीताः हेत्वाभासा इति यत् सूत्रं तैः उद्घोषितं तेषां पञ्च हेत्वाभासानां तत्र उपस्थापनं तैः द्वितीयतत्त्वरूपेण प्रथमाध्यायस्य द्वितीयान्विके उपस्थापितं तत्र हेत्वाभासाः पञ्चविधाः भवन्ति सव्यविचार विरुद्ध प्रकरणसम साध्यसम कालातीताश्चेति एवञ्च तृतीयतत्त्वरूपेण छलस्य स्वरूपनिर्वचनं तैः कृतं तत्र न्यायशास्त्रे त्रिविधं छलं भवति वाक्छलं सामान्यछलम् उपचारछलं चेति तेषां छलत्रयाणामपि तृतीयतत्त्वरूपेण प्रथमाध्यायस्य द्वितीयान्विके तैः उद्घोषितम् एवञ्च जातिः अर्थात् साधर्म्यवैधर्म्याभ्यां
प्रत्यवस्थान रूपा या जाति विद्यते अथवा जाति रूपो जो ही पदार्थ विद्यते सा च जाति चतुर्विंशति विधा विद्यते तासाम जातीनाम एवं च द्वाविंशति प्रकारकम यद निग्रहस्थानम भवति विप्रतिपत्ति अप्रतिपत्तिश्च निग्रहस्थानम तेषां भेदानां चतुर्थ तत्व रूपेण अत्र प्रथमाध्यायस्य द्वितीयान्विके विवेचनं विद्यते। एतदनन्तरं तु द्वितीयाध्यायस्य तत्त्वमत्र उपस्थाप्यते। तत्र द्वितीयाध्यायस्य प्रथमान्विके नवविधं तत्त्वं तत्र उपस्थापनं विद्यते। आदौ तु संशयपरीक्षायाः द्वितीयाध्यायस्य प्रथमान्विके निर्वचनं विद्यते। तत्र सप्तसूत्राणाम् उल्लेखः विद्यते। द्वितीयतत्त्वे प्रमाणसामान्यपरीक्षायाः आलोचनं विद्यते। तत्र त्रयोदशसूत्राणि विद्यन्ते। तृतीये तु प्रत्यक्षपरीक्षायाः निर्वचनं विद्यते। तत्र द्वादशसूत्राणि विद्यन्ते। चतुर्थे अवयविपरीक्षा विद्यते। तत्र चत्वारि सूत्राणि विद्यन्ते। पञ्चमे अनुमानपरीक्षायाः अवसरः विद्यते। तत्र अनुमानपरीक्षायां सूत्रद्वयस्य उल्लेखः विद्यते। षष्ठे तावत् वर्तमानपरीक्षायाः विवेचनं विद्यते। तत्र पञ्चसूत्राणाम् उल्लेखः विद्यते। सप्तमे उपमानपरीक्षायाः विचारः विद्यते। तत्र पञ्चसूत्राणाम् उल्लेखः विद्यते। अष्टमे च शब्दसामान्यपरीक्षायाः निर्वचनं विद्यते। तत्र अष्टसूत्राणाम् उल्लेखः विद्यते। नवमे च शब्दविशेषपरीक्षायाः आलोडनं विद्यते। तत्र द्वादशसूत्राणाम् उल्लेखः विद्यते। द्वितीयाध्यायस्य द्वितीयान्विके तावत् तत्त्वचतुष्टयं विद्यते। तथा प्रथमे तावत् चतुष्ट्वपरीक्षणं द्वादशसूत्रैः कृतं विद्यते। द्वितीये शब्दानित्यत्वस्य विचारः विद्यते। तत्र सप्तविंशतिसूत्राणाम् उल्लेखः विद्यते। तृतीये तावत् शब्दपरिणामस्य चर्चा विद्यते। तत्र अष्टादशसूत्राणाम् उल्लेखः विद्यते। चतुर्थे च शब्दशक्तिपरीक्षायाः आलोडनं विद्यते। तत्र द्वादशसूत्राणाम् उल्लेखः अर्थात् चतुष्टयपरीक्षणावसरे चतुर्विधानि प्रमाणानि प्रत्यक्षानुमानोपमानशब्दाख्यानि एव उत ऐतिह्यम् अर्थापत्ति इत्यादीनि अतिरिक्तप्रमाणानि भवितुम् अर्हन्ति इति परिशीलनं तत्र सूत्रकारैः द्वितीयाध्यायस्य द्वितीयान्विके कृतं। शब्दानित्यत्वविवेचनावसरे शब्दाः वर्णात्मका ध्वन्यात्मका इति द्विधा भवति न्यायमते। तत्र वर्णानां नित्यत्वम् उपगच्छन्ति मीमांसकादयः। तेषां मीमांसकानां मतमपि अत्र अपाकरणं विद्यते। शब्दशक्तिपरीक्षावेलायां गवादिशब्दानां जातौ व्यक्तौ आकृतौ च शक्तिरस्ति इति एतेषां विषयाणां तत्र प्रतिपादनं विद्यते। अन्ततो गत्वा सिद्धान्तरूपेण जात्यवच्छिन्नव्यक्तौ शक्ति इति नैयायिकैः सूत्राभिमुखेन साधिता। यतोहि सूत्रकारैः तत्र सूत्रमुखेन प्रतिपादितं जात्याकृतिव्यक्तयस्तु पदार्थ इति। तृतीयाध्यायस्य प्रथमान्विकस्य विचारः अत्र उपस्थाप्यते। तत्र तृतीयाध्यायस्य प्रथमान्विके नवसंख्याकानि प्रकरणानि तत्र विद्यन्ते। तत्र आदौ इन्द्रियव्यतिरिक्तता आत्मनः नाम आत्मनः शरीरादिव्यतिरिक्तत्वम् इन्द्रियव्यतिरिक्तत्वं तैः आदौ सूत्रत्रयेण अभिहितं। द्वितीये तु देहादिव्यतिरिक्तत्वम् आत्मन अस्ति इति सूत्रत्रयेण प्रतिपादितं। तृतीयाध्यायस्य प्रथमान्विके तृतीये च चक्षुरद्वैतनिराकरणं विद्यते। चतुर्थे मनोव्यतिरेकत्वसाधनं विद्यते। तत्रापि सूत्रत्रयं विद्यते। चक्षु अद्वैतनिराकरणे तु अष्टसूत्राणि विद्यन्ते। पञ्चमे तु आत्मनः नित्यत्वसाधनं विद्यते। तत्र नवसूत्राणाम् उल्लेखः विद्यते। षष्ठे तावद् शरीरपरीक्षायाः विचारः विद्यते। तत्र पञ्चसूत्राणाम् उल्लेखः विद्यते। सप्तमे इन्द्रियभौतिकत्वपरीक्षायाः अवसरः विद्यते। तत्र विंशतिसूत्राणाम् उल्लेखः विद्यते। अष्टमे तावत् इन्द्रियस्य नानात्वप्रतिपादनं विद्यते।
तत्र दशसूत्राणाम् उल्लेखः नवमे तावत् अर्थपरीक्षायावसरः तत्र द्वादशसूत्राणाम् उल्लेखः सूत्रकारैः कृतः विद्यते अनेन क्रमेण तृतीय अध्यायस्य प्रथमान्निके नवप्रकरणानि सन्ति इति अस्माभिः निश्चप्रचं वक्तुं शक्यते तत्र शरीरपरीक्षावेलायां शरीरमत्र पृथिवीजलादि नानाद्रव्यप्रकृतिकम् उत पृथिवीमात्रप्रकृतिकम् इति परीक्ष्यते इन्द्रियभौतिकत्वपरीक्षावेलायां चक्षुरादिन्द्रियाणि विषयैः सम्बन्धं प्राप्य तत् प्रकाशयन्ति उत सम्बन्धप्राप्यैव तान् प्रकाशयन्ति इति परीक्षणं विद्यते चक्षुरद्वैतनिराकरणवेलायां प्रतिपुरुषं चक्षु एकमेवेति पूर्वपक्षस्य निराकरणं विद्यते इन्द्रियज्ञानत्वविवेचनावसरे अत्र प्रतिपुरुषम् इन्द्रियम् एकमेवेति पूर्वपक्षं निराकृत्य इन्द्रियज्ञानत्वम् अत्र उपस्थाप्यते तृतीयाध्यायस्य द्वितीयान्निके तत्र सप्तप्रकरणानि सन्ति प्रथमे तावत् बुद्धे अनित्यत्वप्रसङ्गः विद्यते यत्र तु नवसूत्राणाम् उल्लेखः द्वितीये क्षणभङ्गवादस्य निराकरणं विद्यते तत्र अष्टसूत्राणाम् उल्लेखः तृतीये बुद्धे आत्मगुणत्वसाधनं विद्यते तत्र चतुर्विंशतिसूत्राणाम् उल्लेखः चतुर्थे बुद्धे उत्पन्नापवर्गीयत्वम् इति विषयस्य चर्चा विद्यते तत्र चतुर्णां सूत्राणाम् उल्लेखः एवञ्च पञ्चमे बुद्धे शरीरगुणव्यतिरेकत्वप्रतिपादनं विद्यते तत्र दशसूत्राणाम् उल्लेखः षष्ठे मनःपरीक्षायाः निर्वचनं विद्यते तत्र सूत्रचतुष्टयं विद्यते सप्तमे अदृष्टनिष्पाद्यत्वस्य विवेचना विद्यते तत्र त्रयोदशसूत्राणाम् उल्लेखः विद्यते तत्र क्षणभङ्गवादे विशेषतः क्षणभङ्गवादः बौद्धाः स्वीकुर्वन्ति तत्र क्षणभङ्गवादे पदार्थानां सर्वेषां क्षणिकत्वम् इति बौद्धमतस्य निराकरणमत्र क्रियते बुद्धे आत्मगुणत्वं बुद्धिर्ज्ञानं तच्च मनसो धर्म इति साङ्ख्यानां यद् मतमस्ति तस्य निराकरणं विद्यते एवञ्च आत्मनो विशेषगुणः बुद्धिः इति व्यवस्थाप्यते बुद्धे आशुविनशित्वमत्र व्यवस्थाप्यते मनःपरीक्षावेलायां प्रतिपुरुषं मनसा एकत्वम् अणुत्वं च अत्र संस्थाप्यते अदृष्टनिष्पाद्यत्वनिर्वचनावसरे शरीरोत्पत्तौ दृष्टकारणात् अतिरिक्तस्य अदृष्टस्य अपेक्षायाः निरूपणमत्र अस्माभिः तृतीयाध्यायस्य द्वितीयान्निके कृतं तत्र चतुर्थाध्यायस्य प्रथमान्निके त्रयोदशप्रकरणानि सन्ति तत्र प्रथमे प्रवृत्तिदोषसामान्यपरीक्षायाः निर्वचनं विद्यते यत्र सूत्रद्वयस्य उल्लेखः द्वितीये दोषत्रैराश्यस्य विवेचनं विद्यते तत्र सप्तसूत्राणाम् उल्लेखः तृतीये प्रत्यभावपरीक्षायाः अवसरः तत्र चत्वारि वा चतुर्णां सूत्राणाम् उल्लेखः चतुर्थे शून्यता उपपादनं विद्यते तत्र पञ्चसूत्राणाम् उल्लेखः पञ्चमे ईश्वरोपपादनं विद्यते तत्र सूत्रत्रयस्य उल्लेखः षष्ठे आकस्मिकत्वस्य निर्वचनं विद्यते तत्र सूत्रत्रयस्य उल्लेखः सप्तमे सर्वानित्यत्वनिराकरणं विद्यते तत्र चतुर्णां सूत्राणाम् उल्लेखः अष्टमे सर्वानित्यत्वनिराकरणं विद्यते यत्र पञ्चसूत्राणाम् उल्लेखः नवमे सर्वपृथक्त्वनिराकरणं विद्यते यत्र सूत्रत्रयस्य उल्लेखः दशमे सर्वशून्यतायाः निराकरणं विद्यते तत्र सूत्रचतुष्टयस्य उल्लेखः एकादशे सङ्ख्यैकान्तवादस्य उपस्थापनं निराकरणं च विद्यते तत्र सूत्रत्रयस्य उल्लेखः द्वादशे फलपरीक्षा विद्यते तत्र फलपरीक्षायां दशसूत्राणाम् उल्लेखः त्रयोदशे अपवर्गपरीक्षायाः अवसरः तत्र अपवर्गपरीक्षावेलायां दशसूत्राणाम् उल्लेखः विद्यते यथाजथं सूत्रकारे तत्र सूत्राणाम् अभिधानं कृतं तत्र एवम् अवधातव्यं दोषत्रैराश्यमिति कथनेन दोषानां त्रयराशयः पक्षः रागपक्षः द्वेषपक्षः मोहपक्षः इति तत्र आद्य कामो मत्सरस्पृहा तृष्णा लोभ इति द्वितीयपक्ष क्रोध असूया द्रोह अमर्ष इति तृतीयपक्षमिथ्याज्ञानं विचिकित्सा मानो मदः प्रमाद इति शून्यतोपपादनवेलायां अभावाद्भावोत्पत्तिः यथा बीजनाशात् अङ्कुरोत्पत्ति इति बौद्धमतस्य निराकरणमत्र विद्यते
संख्यैकान्तवाद निर्वचनावसरे सर्वम् एकं ब्रह्मैव सर्वं द्वेधा नित्यानित्यभेदात् सर्वं त्रेधा ज्ञाता ज्ञानं ज्ञेयम् इत्यादय पक्षात्र अपाक्रियन्ते। फलपरीक्षायां कर्मणां फलं भवति न वा इति मनसि निधाय तस्य परीक्षा अत्र कृता विद्यते। अपवर्ग परीक्षा वेलायां ऋणत्रयस्य अपाकरणाय कर्मणाम् अवश्य करणीयत्वात् अपवर्ग एव न घटते इत्यादि शङ्काः पूर्वपक्षरूपेण उपस्थापिता, तदनन्तरं तासां शङ्कानामपि निरासः विद्यते। तत्र चतुर्थाध्यायस्य द्वितीयान्निके वस्तुतः षट् प्रकरणानि विद्यन्ते। प्रथमप्रकरणे तत्त्वज्ञानोत्पत्तेः विचारः विद्यते, तत्र सूत्रकारे सूत्रत्रयस्य उल्लेखः कृतः। द्वितीयप्रकरणे अवयवावयविनौ विचारः विद्यते, तत्र चतुर्दशसूत्राणाम् उल्लेखः। तृतीयप्रकरणे निरवयवत्वस्य विचारः, तत्र अष्टसूत्राणाम् उल्लेखः। चतुर्थप्रकरणे बाह्यार्थभङ्गनिराकरणं विद्यते, यत्र द्वादशसूत्राणाम् उल्लेखः। पञ्चमे तावत् तत्त्वज्ञानविवृद्धिः विद्यते, तस्य स्वरूपनिरूपणावसरे अर्थात् तस्याः स्वरूपनिर्वचनावसरे द्वादशसूत्राणाम् उल्लेखः कृतः। एवञ्च षष्ठप्रकरणे तत्त्वज्ञानपरिपालनम् इति विषयम् उररीकृत्य अत्र चर्चा विद्यते, यत्र सूत्रद्वयं विद्यते। एवञ्च अवयवावयनौ यद् अस्माभिः प्रतिपादितं तत्र अवयवानां समुदाय एव अवयवी नातिरिक्त इति बौद्धमतस्य निराकरणमत्र विहितं विद्यते। निरवयवत्वम् अर्थात् परमाणो अवयवो नास्ति इति प्रतिपादनमत्र विहितं विद्यते। बाह्यार्थभङ्गनिराकरणावसरे स्वप्नवत् प्रपञ्च मिथ्या इति पूर्वपक्षवादिनां मतम् अत्र निराकृतं विद्यते। तत्त्वज्ञानविवृद्धिवेलायाम् आत्मतत्त्वज्ञानस्य उत्पत्तिहेतु समाधिविशेषस्य अभ्यासः एवं जमनियमौ अध्यात्मविधिश्च, तत्र अहिंसा सत्यास्तेय ब्रह्मचर्य अपरिग्रहजमा शौच सन्तोष तपः स्वाध्याय ईश्वरप्रणिधानानि नियमः प्राणायाम प्रत्याहार ध्यानं धारणेति अध्यात्मविधिः ज्ञानग्रहणाभ्यासनिरतैः गुरुशिष्य सब्रह्मचारिभिः सह संवादोऽपि तत्त्वज्ञानहेतुः। तत्त्वज्ञानपरिपालनं बीजप्रहरस्य संरक्षणार्थं कण्टकशाखा आवरणम् इव तत्त्वज्ञाननिर्णयस्य संरक्षणार्थं जल्पवितण्डा च उपयुज्यते नान्यथा। तत्र पञ्चमाध्यायस्य प्रथमान्निके सप्तदशप्रकरणस्य उद्धरणं प्रदत्तं, यत्र पञ्चमाध्यायस्य प्रथमान्निके केवलं तु जातिभेदानामेव विवेचनं विद्यते। तत्र प्रथमप्रकरणे साधर्म्यवैधर्म्यसमजातीनाम् एव स्वरूपं निर्वचनं विद्यते, यत्र सूत्रत्रयस्य उल्लेखः। एवञ्च द्वितीयप्रकरणे उत्कर्षसमाधिजातिषटकस्य परिचयः विद्यते, तत्रापि सूत्रत्रयस्य उल्लेखः। तृतीये प्राप्त्यप्राप्तिसमजातीनाम् उल्लेखः विचारः विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। चतुर्थे प्रसङ्गप्रतिदृष्टान्तसमजाती इति विषयविचाराय सूत्रत्रयस्य उल्लेखः। अनुत्पत्तिसमजातेः स्वरूपनिर्वचनावसरे सूत्रद्वयस्य उल्लेखः पञ्चमे प्रकरणे सूत्रकारैः कृतः। षष्ठप्रकरणे संशयसमजातेः स्वरूपं विवेचितं, यत्र सूत्रद्वयस्य उल्लेखः विद्यते। सप्तमप्रकरणे प्रकरणसमजातेः स्वरूपविवेचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। अष्टमे प्रकरणे हेतुसमजातेः स्वरूपनिर्वचनं विद्यते, यत्र सूत्रत्रयस्य उल्लेखः। नवमे च अर्थापत्तिसमजातेः स्वरूपं विवेचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। दशमप्रकरणे अविशेषसमजातेः स्वरूपनिर्वचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। एकादशप्रकरणे उपपत्तिसमजातेः स्वरूपनिर्वचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। द्वादशप्रकरणे उपलब्धिसमजातेः स्वरूपनिर्वचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। त्रयोदशे प्रकरणे अनुपलब्धिसमजातेः स्वरूपनिर्वचनं विद्यते, यत्र सूत्रत्रयस्य उल्लेखः। अनित्यत्वसमजातेः स्वरूपनिर्वचनाय चतुर्दशप्रकरणे सूत्रकारैः सूत्रत्रयस्य उल्लेखः कृतः। एवञ्च नित्यसमजातेः स्वरूपनिर्वचनाय
पञ्चदश प्रकरणे सूत्रद्वयस्य कार्यसमजातेः स्वरूपनिर्वचनाय, षोडश प्रकरणे सूत्रद्वयस्य, सप्तदश प्रकरणे षट्पक्षी रूप कथाभास स्वरूपनिर्वचनाय पञ्चसूत्राणाम् उल्लेखः सूत्रकारे विहितः। तत्र इदमपि ज्ञातव्यं षट्पक्षी शब्द अनित्यः प्रयत्नानन्तरीकत्वात् इति स्थापनावादिना प्रथमपक्षः, तत्र प्रयत्नकार्यानेकत्वात् कार्यसम इति दूषणवादिनः प्रतिषेधहेतुना द्वितीयपक्षः, स च प्रतिषेध इत्युच्यते तस्य अस्य प्रतिषेधोऽपि समानदोष इति तृतीयपक्ष, स च विप्रतिषेध इत्युच्यते। तयोः प्रतिषेधविप्रतिषेधयोः अपि समानदोषः अनेकान्तिकत्वमिति चतुर्थपक्षः, द्वितीयपक्षस्य दोषम् अभ्युपेत्य तृतीयपक्षे समानं दूषणं प्रसज्यतो दूषणवादिनः मतानुज्ञा प्रसज्यते इति पञ्चमपक्षः, यथा परस्य प्रतिषेधं सदोषम् अभ्युपेत्य प्रतिषेधविप्रतिषेधयोऽपि समानो दोषः मतानुज्ञा प्रसज्यते, तथा स्थापनं सदोषाम् अभ्युपेत्य प्रतिषेधोऽपि समानदोषं प्रसजतो मतानुज्ञा प्रसज्यते इति अयं षष्ठपक्षः। पञ्चमाध्यायस्य द्वितीयान्निके तावत् सप्तप्रकरणानां विवेचनं विद्यते, यत्र प्रथमप्रकरणे प्रतिज्ञाहेत्वन्यत्राश्रितनिग्रहस्थानपञ्चकस्य निर्वचनं विद्यते, तत्र षट्सूत्राणाम् उल्लेखः विद्यते। द्वितीयप्रकरणे प्रकृतोपयोगी वाक्यार्थप्रतिपत्तिफलशून्यनिग्रहस्थानचतुष्टयस्य विचारः विद्यते, यत्र सूत्रकारी सूत्रचतुष्टयस्य उल्लेखः कृतः। तृतीये प्रकरणे स्वसिद्धान्तानुरूपप्रेगाभासनिग्रहस्थानत्रयस्य उल्लेखः विद्यते, यत्र सूत्रत्रयस्यापि उल्लेखः। चतुर्थे च पुनरुक्तनिग्रहस्थानस्य निर्वचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। पञ्चमे तावत् उत्तरविरोधिनिग्रहस्थानचतुष्टयस्य विवेचनं विद्यते, यत्र सूत्रचतुष्टयस्य उल्लेखः। षष्ठप्रकरणे दोषनिरूप्यमतानुज्ञादिनिग्रहस्थानत्रयस्य विचारः विद्यते, यत्र सूत्रत्रयस्य उल्लेखः। सप्तमे प्रकरणे कथकान्योक्तिनिरूप्यनिग्रहस्थानद्वयस्य उल्लेखः, यत्र सूत्रद्वयस्यापि उल्लेखः सूत्रकारैः कृतः। वस्तुतः प्रतिज्ञाहेत्वन्यत्राश्रितानि निग्रहस्थानानि पञ्च भवन्ति, प्रतिज्ञाहानि, प्रतिज्ञान्तरं, प्रतिज्ञाविरोधः, प्रतिज्ञासन्न्यासहेत्वन्तरं चेति। प्रकृतोपयोगिवाक्यार्थप्रतिपत्तिफलशून्यानि निग्रहस्थानानि चत्वारि भवन्ति, अर्थान्तरं, निरर्थकम्, अभिज्ञातार्थम्, अपार्थकमिति। स्वसिद्धान्तानुरूपप्रयोगाभासनिग्रहस्थानानि त्रीणि, अप्राप्तकालं, न्यूनम्, अधिकमिति। पुनरुक्तमिति निग्रहस्थानम्, उत्तरविरोधिनिग्रहस्थानानि चत्वारि, अननुभासनम्, अज्ञानम्, अप्रतिभा, विक्षेप इति। दोषनिरूप्याणि मतानुज्ञादीनि निग्रहस्थानानि त्रीणि, मतानुज्ञा, पर्यनुजोज्योपेक्षणं, निरनुजोज्यानुयोग इति। कथाकन्योक्ति निरूप्यं निग्रहस्थानद्वयम् अपसिद्धान्तहेत्वाभास इति। अनेन क्रमेण अस्माभिः जो हि सूत्रग्रन्थ अवलोकितः, तत्र वस्तुतः पञ्चाध्याया विद्यन्ते, तत्र अन्यकेषु बहूनि प्रकरणानि सन्ति, तत्र कानि कानि तत्त्वानि विवेचितानि सन्ति, कस्मिन् कस्मिन् प्रकरणे केषां केषां तत्त्वानां विवेचनं विद्यते, तत्र प्रथमाध्यायस्य प्रथमान्निके कियन्ति प्रकरणानि सन्ति, प्रथमाध्यायस्य द्वितीयान्निके कियन्ति प्रकरणानि सन्ति, तत्र च के के विषयाः सन्ति, अर्थात् केषां केषां विषयाणां कस्मिन् कस्मिन् प्रकरणे निर्वचनं विद्यते, तत्सर्वम् अत्र अस्माभिः द्वितीये पाठे अस्माभिः न्यायदर्शनं न्यायसूत्रग्रन्थं मनसि निधाय तत्र प्रतिपादितानाम् अध्यायानाम् अध्यायेषु अन्यकानाम् अन्यकेषु प्रकरणानां विवेचनम् अत्र उपस्थापितम्। एतत् सर्वम् अत्र उपस्थाप्य अत्रैव विरमामि। धन्यवादः। नमो नमः।